सुता कांताक्षि पंकेरुह सन्दिक्षीरकणोदितं निहदते जातो पुराणे श्रदो श्रेयस्साधनतां ददानमनुषं शैव प्रमोदावहं रुद्राक्षं शितरक्षकं तदमितं कुर्यात् सदा मङ्गलम् संबन्धातिशयं सदा विरतयत्यागाङ्ग योगाङ्ग सद्भोगाङ्ग प्रतिवेदभिन्नतनः सत्यन्तसङ्गस्वदं लिङ्गाङ्गद्वयतामरस्य विलसश्चेतस्वरूपप्रदं लिङ्गं श्रीकरमुत्तमं तदमितं कुर्यात् सदा मङ्गलम् पीत्वा यत्परमं पवित्रममलं कैलासजल्योलसा सर्वोदग्रवरप्रदेशपदवी सोपानवोऽयं सदा भक्त्या भूमितले समाहितपतिं सम्प्राप्नुवन्त्यादरात् तत्पादोदकमिष्टदं समधिकम् कुर्यात् सदा मङ्गलम् लोकेशां भवमङ्गलाष्टकमिदं सर्वेषु सिद्धिप्रदं भक्त्या यः पठिते प्रवृत्तहृदया त्याज्यं सदीर्घैर्मोह श्रीनिर्वाणमुदात्तये विरचितं यो वा शृणत्योदरात् संस्तस्य सदाशिवः समधिकम् कुर्यात् सदा मङ्गलम् हराः ॐ तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव गौरीपतीत्यङ्ग्रीकं स्मरामि सावधानस्य लग्नस्सावधान सुमुहूर्तस्सावधान पार्वती परमेश्वर ध्यानं सावधानं जय मङ्गलं जय नमः पार्वती